धारणं करिष्ये मांगल्य पूजां करिष्ये अस्मिन् स्वर्णमनो मांगल्य देवतां ध्यायामि महालक्ष्मीं ध्यायामि ओम हिरण्यवर्णां हरणीं सुवर्णरत्नत्रयां चन्द्रां लक्ष्मीं जातवेदो महावः सत्तूमि विदडपना पुनन्दो यत्र धीरामनाथावा नमस्काराद अत्रासकादसख्यानि दानदय भद्रेदान् लक्ष्मीर्निहितादिवासे अस्मिन् स्वर्णमणो मांगल्य देवता महालक्ष्मीं ध्यायामि आवाहयामि ओं ताम् आवाहयामवेदो लक्ष्मीमनभगामिनीं यस्यां हिरण्यं वन्दे रङ्गामिष्टं पुरदानः आसनं समर्पयामि अष्टपूर्वामृतमध्यादस्मिन् श्रीन्देवी वक्वरे श्रीर्मादेवी जुहरा पाद्यं समर्पयामि काञ्जोत्मिरामिरण्यप्राकारा मात्राञ्जलन्दें तत्तान्तर्पजन्ते पद्मेतरामत्मन्ना अर्घ्यं समर्पयामि चन्द्रां प्रभाताञ्जलदाञ्जलन्ते आम्पत्मनें शरणमहं प्रपद्ये लक्ष्मीन्मेणुत्तरां दाम्ने आदमनीयं समर्पयामि आदित्यवर्णे तपसोदरादो वनस्पतिस्तववृक्षोदबिल्वः तस्य फलानन्दमाया वाक्या लक्ष्मेः मधुपर्कं समर्पयामि ओं चन्द्रां प्रभाताञ्जलदाञ्जलन्ते श्रीं लोके देवदुष्टामदाराञ्चाम्पत्मनें लक्ष्मीन्मेणुत्तरां दाम्ने माधवनीयं समर्पयामि उपैतमान् देवतः कीर्तस्य मणिनादः प्रातर्भूतोत्तराक्षेत्मङ्गेत्तमद्धन्तदानमे वस्त्रात्युपदानार्थमक्षरान् समर्पयामि क्षुप्यपादामलान् ज्येष्ठां लक्ष्मे अभूतमदवर्धन्तदर्वान्नन्दमेग्रहात् वस्त्रात्युपदानार्थे अक्षरान् समर्पयामि गन्धद्वारान्तरादर्शम् ईश्वरीं सर्वभूतानान्दामिहोपक्वरे श्रीं गन्धाक्षरकुङ्कुमाचूर्णं समर्पयामि मनदक्काममाकूतं वादसत्यमदेमे श्रीराञ्जशः पुष्पाणि समर्पयामि श्रीजय नमः लक्ष्मी नमः उपलादी नमः षष्ठी नमः इंद्रसेनाजी नमः महालक्ष्मी नमः उदारान् श्रीदेवी भूदेव्यै नमः समस्तोपदारान् समर्पयामि सर्वेभ्यो धूपदीपा समर्पयामि नैवेद्यं महानैवेद्यं निवेदयामि सर्वेभ्यो ब्राह्मणेभ्यो नमः श्री सूक्तादजपं गुरुद्धं नामहरणें जानवेदो लक्ष्मी महानें यस्यां हिरण्यं विन्दे रङ्गामश्शम्भुरजानहं नष्टपूर्वां लोके देवदुट्टामधादादामत्तने वेन्द्रनमृपत्ये लक्ष्मीर्न सदा आत्मामृणे तवशोजयालो मनस्तरस्तव वृक्षोदबिल्वहानस्समलानमदानदन्तमाजान्तराजास्य वाक्या लक्ष्मीः उभयधमान् देवलगक्यन्तिस्य मणिनादः प्रातर्भोदोत्तिराट्येत्मङ्गेत्यवृद्धन्तदातमे मदाञ्जेट्टालक्ष्मीर्नाशजाम्यहमभोधमदवन्तन्त सर्वान्तदमेग्रहात् ग्रन्थद्वारान्तरातिरिषान्तमट्टाङ्करीरणीके सर्वभूतानान्ताङ्गोपक्वजे श्रियं मनसक्काममागोदिं पाठः सत्यमडीमहे सोनारभौन्यस्मय श्रीप्रियदामिनः वैषं तव कर्तमाश्रियं वादिकमे कुले माधरं बद्धमाननीमावस्सरन्तसिद्धानि दिग्गेर्मेग्रहे निजदेवी माधरग्रश्रियं वादिकमे कुले आर्द्रामुत्करणे वट्यं सुवर्णाखेव माननीय सूर्यामिरण्डजीलक्ष्मे तां मा भगजातवेदो लक्ष्मीमनवगामिनी यस्या हिरण्यं प्रभोदन्तावोधास्योस्माहानुतेजं पुरुडानकं महादेवी च विद्महे विद्मपत्नी च धीमहि श्रीप्रचोदयात् सख्यानि दानदय भद्रेतान् लक्ष्मीर्नहितादिवासे श्रीर्वक्षस्त्वमारिश्वमारो अज्ञमावेदात्सोभमानं महिञ्जते धान्यन्दनं पशुं भवत्रलाभं धनं दीर्घमायोः ओम प्रजापतिस्तोमकं राजा नमसदता तन्द्रजो वेदा अन्वसज्जन्ता तानि हस्ते गुरुता अतः सीता सावित्री माङ्गल्यं तन्तुनानेन लोकरक्षणपदादन कण्ठे बध्नामि सुभगे शान्तिव सरदां शतं सुमङ्गलेरजं वधूरिवापं समेन पश्यदा शोभाज्ञमस्ते तद्वाराराष्टं विपरेतना
సమహార్తాస్త